पत्रालयद्वारा संस्कृतम् इति पाठ्यक्रमस्य प्रवेशः इति सोपानस्य अनुशिक्षणे स्वागतम्। अस्मिन् भागे वयं प्रथमपुरुषस्य सर्वनामशब्दान् पठामः। एतानि वाक्यानि पश्यता। रामः। रामः वनं गच्छति। सः लङ्कां गच्छति। सः युद्धं करोति। पश्यन्तु, अत्र रामः इति संज्ञावाचकपदम् अस्ति। अत्र रामः इति पदस्य स्थाने सः इति पदं प्रयुक्तम् अस्ति। सः इत्युक्ते वः, हि। संज्ञावाचकपदस्य स्थाने यत् पदं प्रयुक्तं भवति तत् सर्वनामपदं भवति। एते सर्वनामशब्दाः त्रिषु लिङ्गेषु भवन्ति, यथा पुल्लिङ्गे सः, तौ, ते, एषः, एतौ, एते, कः, कौ, के। स्त्रीलिङ्गे सा, ते, ताः, एषा, एते, एताः, का, के, काः। नपुंसकलिङ्गे तत्, ते, तानि, एतत्, एते, एतानि, किं, के, कानि। अधुना एतेषु पुल्लिङ्गसर्वनामशब्दानां वाक्यप्रयोगं पश्यामः। यथा एषः चषकः। एषः कः? एषः चषकः। अत्र एषः इति समीपवस्तुसूचकः शब्दः अस्ति। एषः इति पुल्लिङ्गशब्दस्य एकवचनरूपम् अस्ति। चषकः इति अकारान्तपुल्लिङ्गशब्दस्य एकवचनरूपम् अस्ति। कः इति प्रश्नवाचकः पुल्लिङ्गशब्दस्य एकवचनरूपम् अस्ति। एतौ चषकौ स्तः। एतौ कौ स्तः। एतौ चषकौ स्तः। पश्यन्तु, चषकौ इति चषकः इति अकारान्तपुल्लिङ्गशब्दस्य द्विवचनम् अस्ति। एतौ इति एषः इति पुल्लिङ्गशब्दस्य द्विवचनम् अस्ति। कौ इति प्रश्नवाचकः अस्ति। कः इति शब्दस्य द्विवचनम् अस्ति। एते चषकाः सन्ति। एते के सन्ति? एते चषकाः सन्ति। चषकाः इति चषकः इति अकारान्तपुल्लिङ्गशब्दस्य बहुवचनम् अस्ति। एते इति एषः इति पुल्लिङ्गशब्दस्य बहुवचनम् अस्ति। के इति प्रश्नवाचकः अस्ति। कः इति पुल्लिङ्गशब्दस्य बहुवचनम्। एषः शुनकः अस्ति। एषः कः अस्ति? एषः शुनकः अस्ति। एतौ शुनकौ स्तः। एतौ कौ स्तः। एतौ शुनकौ स्तः। एते शुनकाः सन्ति। एते के सन्ति? एते शुनकाः सन्ति। एवं समीपवस्तुसूचनार्थम् एषः, एतौ, एते इति शब्दानाम् उपयोगः भवति। एषः इति एकवचने, एतौ इति द्विवचने, एते इति बहुवचने। एते शब्दाः पुल्लिङ्गसर्वनामशब्दाः पुल्लिङ्गशब्दैः सह उपयुज्यन्ते। दूरस्थवस्तुसूचनार्थं के शब्दाः सन्ति? सः, तौ, ते। अधुना वाक्यप्रयोगं कुर्मः। सः सौचिकः अस्ति। सः कः अस्ति? सः सौचिकः अस्ति। सः बालकः अस्ति। सः कः अस्ति? सः बालकः अस्ति। तौ बालकौ स्तः। तौ कौ स्तः। तौ बालकौ स्तः। ते बालकाः सन्ति। ते के सन्ति? ते बालकाः सन्ति। ध्यानेन स्मरन्तु, कः, कौ, के इति शब्दाः सन्ति किल? एते अपि पुल्लिङ्गसर्वनामशब्दाः। एते प्रश्नवाचकाः सन्ति। कः इति एकवचने, कौ इति द्विवचने, के इति बहुवचने। एते पुल्लिङ्गशब्दैः सह उपयुज्यन्ते। वाक्यप्रयोगं कुर्मः। एषः कः वृक्षः?
एषः वटवृक्षः। एषः कः? एषः देवालयः। एतौ कौ? एतौ वृद्धौ। एते के? एते बालकाः। शृण्वन्तु, पुनः वदामि। समीपस्थवस्तूनां कृते एषः, एतौ, एते। दूरस्थवस्तूनां कृते सः, तौ, ते। प्रश्नकरणार्थं कः, कौ, के। एते शब्दाः पुल्लिङ्गशब्दैः सह उपयुज्यन्ते। अधुना स्त्रीलिङ्गे के सर्वनामशब्दाः सन्ति इति पठामः। एषा, एते, एताः। सा, ते, ताः। का, के, काः। अधुना एकैकं पश्यामः। एषा दोला। एषा का? एषा दोला। एषा इति समीपवस्तुसूचकः स्त्रीलिङ्गसर्वनामशब्दः अस्ति। एकवचनरूपम् अस्ति। दोला इति स्त्रीलिङ्गशब्दस्य एकवचनरूपम् अस्ति। का इति प्रश्नवाचकः अस्ति। स्त्रीलिङ्गसर्वनामशब्दस्य एकवचनरूपम् अस्ति। एतानि वाक्यानि पश्यन्तु। एषा माला। एषा बालिका। एषा चटका। एषा घटिका। एषा महिला। एषा अजा। एषा चालिका। एषा लता। अत्र बालिका, दोला, चटका इत्यादि भिन्नानि नामपदानि सन्ति। एषा इति पदं सर्वत्र समानम् अस्ति। अतः एषा इति सर्वनामपदम् अस्ति। एषा इत्युक्ते दिस् इत्यर्थः। एषा इति स्त्रीलिङ्गसर्वनामपदस्य एकवचनम् अस्ति। अधुना द्विवचनं पठामः। एते दोले स्तः। एते के स्तः? एते दोले स्तः। पश्यन्तु, एते इति समीपवस्तुसूचकस्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। दोले इति आकारान्तस्त्रीलिङ्गशब्दस्य द्विवचनम् अस्ति। के इति प्रश्नवाचकस्त्रीलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। एतादृशान् अन्यान् अपि शब्दान् पश्यामः। एते माले। एते बालिके। एते चटके। एते घटिके। एते महिले। एते अजे। एते पिपीलिके। एते लते। अधुना बहुवचनं पठामः। एताः दोलाः सन्ति। एताः काः सन्ति? एताः दोलाः सन्ति। एताः इति समीपवस्तुसूचकः शब्दः अस्ति। स्त्रीलिङ्गसर्वनामशब्दः अस्ति। बहुवचनम् अस्ति। दोलाः इति स्त्रीलिङ्गशब्दस्य बहुवचनम् अस्ति। काः इति स्त्रीलिङ्गसर्वनामशब्दस्य बहुवचनम् अस्ति। प्रश्नवाचकश्च अस्ति। एतानि वाक्यानि पश्यन्तु। एताः मालाः। एताः बालिकाः। एताः चटकाः। एताः घटिकाः। एताः महिलाः। एताः अजाः। एताः पिपीलिकाः। एताः लताः। अवधानेन पश्यन्तु। एषा दोला अस्ति। एषा का अस्ति? एषा दोला अस्ति। एते दोले स्तः। एते के स्तः? एते दोले स्तः। एताः दोलाः सन्ति। एताः काः सन्ति? एताः दोलाः सन्ति। समीपवस्तुसूचनार्थं एषा, एते, एताः इति शब्दानाम् उपयोगः भवति। एषा इति एकवचने, एते इति द्विवचने, एताः इति बहुवचने। एते शब्दाः स्त्रीलिङ्गशब्दैः सह प्रयुक्ताः भवन्ति। दूरस्थवस्तुसूचनार्थं के शब्दाः सन्ति? सा, ते, ताः इति। अधुना वाक्यप्रयोगं कुर्मः। सा अजा। सा का अस्ति? सा अजा अस्ति। सा घटिका।
सा का अस्ति? सा घटिका अस्ति। ते अजे, ते के स्तः? ते अजे स्तः। ताः अजाः, ताः काः सन्ति? ताः अजाः सन्ति। दूरस्थवस्तुसूचनार्थं सा, ते, ताः इति शब्दानाम् उपयोगः भवति। सा इति एकवचने, ते इति द्विवचने, ताः इति बहुवचने। एते शब्दाः स्त्रीलिङ्गशब्दैः सह प्रयुक्ताः भवन्ति। ध्यानेन स्मरन्तु। का, के, काः इति शब्दाः सन्ति किल? एते अपि स्त्रीलिङ्गसर्वनामशब्दाः। एते प्रश्नवाचकाः सन्ति। का इति एकवचने, के इति द्विवचने, काः इति बहुवचने। एते स्त्रीलिङ्गशब्दैः सह उपयुज्यन्ते। आगच्छन्तु वाक्यप्रयोगं कुर्मः। एषा का नदी? एषा गङ्गा नदी। का गायिका? एषा गायिका। के पुष्पमाले? ते पुष्पमाले। के गायतः? गायिके गायतः। काः सुवर्णमालाः? ताः सुवर्णमालाः। काः क्रीडन्ति? बालिकाः क्रीडन्ति। शृण्वन्तु, पुनः वदामि। समीपस्थवस्तूनां कृते एषा, एते, एताः। दूरस्थवस्तूनां कृते सा, ते, ताः। प्रश्नकरणार्थं का, के, काः इति सर्वनामशब्दाः भवन्ति। एते स्त्रीलिङ्गशब्दैः सह उपयुज्यन्ते। अधुना नपुंसकलिङ्गे के सर्वनामशब्दाः सन्ति इति पठामः। नपुंसकलिङ्गे सर्वनामशब्दाः सन्ति एतत्, एते, एतानि, तत्, ते, तानि, किं, के, कानि। अत्र पश्यन्तु। एतत् खनित्रम्, एतत् गृहम्, एतत् भित्तिकम्, एतत् फलम्। अत्र खनित्रं, गृहम् इत्यादि भिन्नानि नामपदानि सन्ति, किन्तु एतत् इति पदं सर्वत्र समानम् अस्ति। अतः एतत् इति सर्वनामपदम् अस्ति। एतत् इत्युक्ते दिस् इति अर्थः। समीपस्थवस्तुसूचनार्थम् एतत् इति पदस्य उपयोगः भवति। अधुना वाक्यं पश्यामः। एतत् किम्? एतत् फलम् अस्ति। एतत् इति समीपवस्तुसूचकः नपुंसकलिङ्गशब्दः अस्ति। एकवचनम् अस्ति। किम् इति प्रश्नवाचकः अस्ति। एकवचनम् अस्ति। फलम् इति अकारान्तनपुंसकलिङ्गशब्दस्य एकवचनम् अस्ति। एतत् इति नपुंसकलिङ्गसर्वनामपदस्य एकवचनम् अस्ति। अधुना द्विवचनं पठामः। एते के स्तः? एते गृहे स्तः। एते इति एतत् इति नपुंसकलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। के इति प्रश्नवाचकः अस्ति। किम् इति नपुंसकलिङ्गसर्वनामशब्दस्य द्विवचनम् अस्ति। गृहे इति गृह इति अकारान्तनपुंसकलिङ्गशब्दस्य द्विवचनम् अस्ति। एतानि कानि सन्ति? एतानि करवस्त्राणि सन्ति। एतानि इति एतत् इति नपुंसकलिङ्गशब्दस्य बहुवचनम् अस्ति। कानि इति प्रश्नवाचकः अस्ति। किम् इति नपुंसकलिङ्गशब्दस्य बहुवचनम् अस्ति। करवस्त्राणि इति करवस्त्रम् इति अकारान्तनपुंसकलिङ्गशब्दस्य बहुवचनम् अस्ति। एतत् फलम् अस्ति। एतत् किमस्ति? एतत् फलम् अस्ति। एते फले स्तः। एते के स्तः? एते फले स्तः। एतानि फलानि सन्ति। एतानि कानि सन्ति? एतानि फलानि सन्ति। एवं समीपवस्तुसूचनार्थम् एतत्, एते, एतानि इति शब्दानाम् उपयोगः भवति। एतत् इति एकवचने,
एते इति द्विवचने, एतानि इति बहुवचने। एते शब्दाः नपुंसकलिङ्गशब्दैः सह उपयुज्यन्ते। दूरस्थवस्तुसूचनार्थं के शब्दाः सन्ति? तत्, ते, तानि इति। अधुना वाक्यप्रयोगं कुर्मः। तत् किं? तत् गृहम् अस्ति। तत् इति एकवचनं, किम् इति एकवचनं, गृहम् इति एकवचनं। ते के स्तः? ते बसयाने स्तः। ते इति द्विवचनं, के इति द्विवचनं, बसयाने इति द्विवचनं, स्तः इति द्विवचनम् अस्ति, क्रियापदम् अस्ति। तानि कानि सन्ति? तानि कदलीफलानि सन्ति। किं तानि मधुराणि? आम्, तानि मधुराणि सन्ति। मधुराणि इति शब्दः विशेषणपदम् अस्ति। कदलीफलानि इति शब्दः विशेष्यपदम् अस्ति। अर्थात् मधुराणि इति पदं कदलीफलानां वैशिष्ट्यं सूचयति। तानि इति बहुवचनम् अस्ति। कानि इति बहुवचनम् अस्ति। कदलीफलानि इति बहुवचनम् अस्ति। मधुराणि इति बहुवचनम् अस्ति। एवं दूरस्थवस्तुसूचनार्थं तत्, ते, तानि इति शब्दानाम् उपयोगः भवति। तत् इति एकवचने, ते इति द्विवचने, तानि इति बहुवचने। एते शब्दाः नपुंसकलिङ्गशब्दैः सह उपयुज्यन्ते। ध्यानेन स्मरन्तु। किं, के, कानि इति शब्दाः सन्ति किल? एते अपि नपुंसकलिङ्गसर्वनामशब्दाः। एते प्रश्नवाचकाः सन्ति। किम् इति एकवचने, के इति द्विवचने, कानि इति बहुवचने। वाक्यप्रयोगं कुर्मः। एतत् किं फलम्? एतत् आम्रफलम्। एते के? एते पुष्पे। एतानि कानि? एतानि छत्राणि। कानि पतन्ति? पर्णानि पतन्ति। शृण्वन्तु, पुनः वदामि। समीपस्थवस्तूनां कृते एतत्, एते, एतानि। दूरस्थवस्तूनां कृते तत्, ते, तानि। प्रश्नकरणार्थं किं, के, कानि इति नपुंसकलिङ्गसर्वनामशब्दाः सन्ति। अस्मिन् पाठे अस्माभिः सर्वनामशब्दाः पठिताः। एतेषु समीपवस्तुसूचनाय एषः, एतौ, एते इति पुल्लिङ्गे, एषा, एते, एताः इति स्त्रीलिङ्गे, एतत्, एते, एतानि इति नपुंसकलिङ्गे। दूरस्थवस्तुसूचनाय सः, तौ, ते इति पुल्लिङ्गे, सा, ते, ताः इति स्त्रीलिङ्गे, तत्, ते, तानि इति नपुंसकलिङ्गे। प्रश्नवाचकाः सर्वनामशब्दाः। कः, कौ, के इति पुल्लिङ्गे, का, के, काः इति स्त्रीलिङ्गे, किं, के, कानि इति नपुंसकलिङ्गे। एते सर्वनामशब्दाः प्रथमपुरुषस्य कर्तृपदानि भवन्ति इति। अग्रिमपाठे पुनः मिलामः। धन्यवादः।